कस्मिंश्चित् वने एकः शृगालः वसति स्म। एकदा सः आहारम् अन्विष्यन् नगरम् आगतवान्। तं दृष्ट्वा अनेके शुनकाः भषन्तः समीपम् आगतवन्तः। शृगालः भीत्या धावितुम् उद्युक्तः। शुनकाः अपि तस्य अनुसरणं कृतवन्तः। शृगालः प्राणभयात् धावित्वा रजकगृहं प्रविष्टवान्। तत्र नीलरसेन परिपूर्णितम् एकं महाभाण्डम् आसीत्। तत्र अन्धकारम् आसीत्। अतः शृगालः न दृष्टवान्। सः तस्मिन् भाण्डे पतितवान्। यदा सः बहिः आगतवान् तदा तस्य नीलवर्णं दृष्ट्वा शुनकाः एषः एव सः शृगालः इति न ज्ञातवन्तः। अनन्तरं शृगालः अत्र तत्र अटित्वा वनम् आगतवान्। नीलवर्णशृगालं दृष्ट्वा अन्यप्राणिनः भीताः। तदा शृगालः उक्तवान्, भोः भयं मास्तु, भवतां रक्षणार्थं देवः मां प्रेषितवान्। अतः इतः परम् अहमेव भवतां राजा इति। एवं सः शृगालः राजा अभवत्। सर्वे मृगाः तस्य सेवां कुर्वन्ति स्म। तस्य कृते आहारम् आनयन्ति स्म। एवमेव सः शृगालः आनन्देन विना कष्टं जीवनं करोति स्म। एकदा मृगाणां मेलनम् आसीत्। तदा दूरतः एकशृगालसमूहस्य रवः श्रुतः। श्रुत्वा सः शृगालः सन्तुष्टः जातः। अनन्तरं पुलकितः सः उत्थाय नेत्रं निमील्य तारस्वरेण रवं कर्तुम् आरब्धवान्। तदा सर्वे प्राणिनः एषः सामान्यशृगालः इति ज्ञातवन्तः। अतः क्रोधेन ते प्रहारं कृत्वा तं मारितवन्तः।